ఓం నమో వెంకటేశాయ కాంతాయ కళ్యాణ నిధయే శ్రీ నిదయే శ్రీవేంకటవాసా శ్రీనివాసాయ లక్ష్మీసవిభ్రామలసుమచక్షుషే చక్షుషే వెంకటేశాయ మంగళం श्रीवेङ्कटात्रिशृङ्गाग्रमङ्गलाभरणाग्रये मङ्गलानाम् निवासाय श्रीनिवासाय मङ्गलम् सर्वावयवसौन्दर्यसम्पदा सर्वचेतसाम् सदा सम्मोहनायास्तु वेङ्कटेशाय मङ्गलम् नित्याय निरवत्याय सत्यानन्दचिदात्मने सर्वान्तरात्मने सर्वांतरात्मने मङ्गलम् स्वतः सर्वविदे सर्वशक्तये सर्वशेषिणे सुलभाय सुशीलाय वेङ्कटेशाय मङ्गलम् परस्मै ब्रह्मणे पूर्णकामाय परमात्मने प्रयुञ्जे परतत्त्वाय वेङ्कटेशाय मङ्गलम् अकालतत्त्वमस्रान्तमात्मानमनुपश्यताम् अतृक्यामृतरूपाय वेङ्कटेशाय मङ्गलम् प्रायः स्वचरणपुंसांसरण्यत्वेन पाणिना कृपया दिशते श्रीमद्वेङ्कटेशाय मङ्गलम् दयामृततरङ्गिण्यास्तरम् गैरिवसीतलहे अपाङ्गै सिञ्चते विश्वम् वेङ्कटेशाय मङ्गलम् स्रग्भूषाम्बरहीतीनां सुषमावहमूर्तये सर्वातिशमनायास्तु वेङ्कटेशाय मङ्गलम् श्रीवैकुण्ठविरक्ताय स्वामिपुष्करिणीतटे रमया रममाणाय वेङ्कटेशाय मङ्गलम् श्रीमत्सुन्दरजा सर्वलोकनिवासाय श्रीनिवासाय मङ्गलम् मङ्गलाशासनफरैर्मदाचार्यपुरोगमे सर्वैश्च पूर्वैराचार्यै सत्कृतायास्तु मङ्गलम् श्रीपद्मावतीसमेता श्रीश्रीनिवासपरब्रह्मणे नमः